ॐ नमश्चण्डिकायै ॐ नमश्चण्डिकायै ॐ नमश्चण्डिकायै अथो पञ्चमोऽध्यायः विनियोगः। ॐ श्री उत्तरचरित्रस्य रुद्रऋषिः महासरस्वती देवतावनुष्टुप्छन्दः भीमाशक्तिः भ्रामरिबीजं सूर्यस्तत्तं तां वेदस्वरूपम् महासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठ विनियोगः। ध्यानम् ॐ घण्टशूलहलानि शङ्खमूसले चक्रं धनुः सायकम् हस्तावजैर्धतिं घनान्तबिलसच्छितां शुतुल्यप्रभम् गौरीदेहसमुद्भवम् त्रिजगतामधरभूतम् महापूर्वमत्र सरस्वतीमनुभजे शुम्भादिदैत्यार्दिनीम्। ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भभ्यं तुराभ्यं शचीपतेः त्रैलोक्यं पुरा शुम्भनिशुम्भभ्यं असुरभ्यं शचीपतेः त्रैलोक्यं यज्ञभागश्च हृतामोदबलाश्रयात् तमेव सूर्यतां तद्वत् अधिकारं तथैन्दवम् कौबेरमथो यावञ्च चक्राते वरुणस्य च तमेव पवनार्धिं च चक्रोतुर्भन्निकर्म च ततो देवा विनिर्धूता भ्रष्टराज्यः पराजितः कृताधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्य पराजिताम् तयास्माकं वरो दत्तो यथाप्सुस्मिताखिला भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतिं देवा धीमवन्तं नगेश्वरम् युग्मस्तत्र ततो देवीं विष्णुमायं प्रतुष्टुः देवाऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमो प्रकृत्यै भद्रायै नियताः प्रणतास्मताम् रुद्रायै नमो नित्यायै गौर्यै धात्रै नमो नमः ज्योत्स्नायै चन्द्ररूपिण्यै सुखायै सततं नमः कल्याणै प्रणतां विद्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै गुब्धितां लक्ष्म्यै शर्मण्यै ते नमो नमः दुर्गायै दुर्गपरायै सरायै सर्वकारिण्यै ख्यातै तथैव कृष्णायै धूम्रायै सततं नमः ओतिसम्मातिहोतिरुद्रायै रतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु यतो नित्यविधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शुद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमोस्तस्यै नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमोस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमोस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमोस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्यै व्याप्तिदेव्यै नमो नमः चीतिरूपेण या कृत्स्नं यतोऽध्याप्यो स्थिता जगत् नमोस्तस्यै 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 नमो नमः स्तुतासूरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतशरीरी शुभानि भद्राण्यभिहन्तु चापदः या सम्प्रतं युद्धत्त स्थापितैरस्माभिर्षा च सुरैर्नमस्यते या च स्मिता तत्क्षणमेव हन्ति न सर्वापदभक्तिविनम्रमूर्तिभिः ऋषिरुवाच एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययौ तये जह्नव्यान् दीपनन्दन सा ब्रवीत्तान् सुरान् श्रुभुर्वोद्भिः स्तूयतेऽत्र का शोरिरपूषतश्चास्य समुद्भूता ब्रवीच्छीवा स्तोत्रं ममैतः क्रियते शुम्भदैत्यनिराकृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद् यत्तस्य पार्वत्या निःसृताम्बिका कौशिकृति समस्तेषु ततो लोकेषु गीयते तस्यां विनिर्गतायस्तु कृष्णा भूत्सापि पार्वती कालिकेति समाख्याता हिमाचलकृताश्रया ततोऽम्बिकां परं रूपं बिभ्राणं सुमनोहरम् ददर्श चण्डयो मुण्डश्च वृत्तौ शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा कात्यास्ते स्त्रीमहाराज भाषयन्ति हिमाचलम् नैव तादृक्कचिद्रूपं दृष्टं केनचिदोत्तमं गायतां काप्यसौ देवी गृहतां च सुरेश्वर स्थिरात्नमति चार्वङ्गी दूतयन्ति दिशा दिशस्तिष्वा सा तु तिष्ठति दैत्येन्द्रो तां भवान् द्रष्टुमर्हति यानि रत्नानि मनोयो गजाश्चादिनी वै प्रभो त्रैलोक्ये तु समस्तानि सम्प्रतं भान्ति ते गृहे दैवाैरावतः समानीतो भोजरत्नं पुरन्दरात् पारिजातो तरुश्चायं तथैवोच्चैश्रवाहयः विमानं हंससंयुक्तम् एतत् तिष्ठति तेऽङ्गन रत्नभूतोमिहानितं यदासीदो वेदो समुद्भवम्